मुनित्रय प्रार्थना। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ॐ नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्या संप्रदाय प्रवर्तकेभ्यो मुनिभ्यो महद्भ्यो गुरुभ्यः। We will continue the Krut Prakaranam. Nwin Prachayasya continuation. 3 to 72. Ave Yajaha. Nwin iti anuvartate. Mantre api. Mantra Vishayaha. Chandasi Vishayaha. अवे यजः अव इति उपपदम् उपपद सप्तमी अवे इति यज् इति धातुः यज देवपूजायाम् इति धातुः अव इति उपपदे यज देवपूजायाम् इति धातोः ण्विन् प्रत्ययो भवति मन्त्रे विषये. So naturally we have to quote a mantra from chandaha. Udaharanam tvam yajne varunasya avaya. Avaya iti udaharanam. Avapurvaka yaj dhatuhu. Ava plus yaj. Atra nipatana vishayaha avaya iti atra padam nipatyate mantre vishaye. We will go to the next sutra. Vijupe Chandasi. Yaj will continue. Anuvruttaha. Yaj dhatoho Vich prachayo bhavati. Vich iti atra nutana prachayaha sutre eva nibaddhaha vartate. विजुपे छंदसि विच उपे इति संधि विभागः. छंदसि इत्युक्ते छंदसि विषये. उप इति उपपदम् उपपद सप्तमी उपे इति. उप उपपदे यज देवपूजायाम् इति धातोः छंदसि विषये विच प्रत्ययो भवति. Upa is the upapadam and which is the prachayaha and then yaj is the dhatuhu. Atra udaharanam vadamaha upayadbhihi urdhvam vahanti. Atra upayadbhihi upayat iti padam. Upayat iti shabdaha atra nipachyate. उपपूर्वक यज धातोः विच प्रत्ययः. विच सर्वलोपी. सो उपयज् प्लस विच उपयज् इति भवति. जकारस्य व्रश्च भ्रश्च सृज मृज यज राज छसां सहा इति सूत्रेण सकारः. जकारस्य सकारः जस्त्वं डकारः वा अवसाने इति चर्त्वं टकारः. उपयट् इति शब्दः. किमर्थम् इदम् उच्यते इति प्रश्नः क्रियते. यावता अन्येभ्योऽपि दृश्यते इति कमिङ्ग् सूत्रेण यजेरपि विच् प्रत्ययः सिद्धः एव. Then why this is to be here quoted separately? This is सिद्धे सति आरंभो नियमार्थः इति परिभाषया नियमार्थम एतत् सूत्रम. That means what is the niyama here? Niyama means restriction.
यजेर्धातोः नियमार्थं छन्दसि एव उपयुज्य भवति न भाषायाम् इति। उपयट् इति शब्दस्य प्रयोगः छन्दसि एव भवति न तु भाषायाम् इति नियमार्थम् अत्र पृथक्तया एतत् सूत्रम् अत्र उट्टङ्कितम् आसीत्। नेक्स्ट सूत्र 3-74 आतो मनिन् क्वनिप् वनिपश्च छन्दसि इति अनुवर्तते। अत्र मनिन् क्वनिप् वनिप् इति प्रत्ययत्रयम् च इति अत्र चकारात् पूर्वप्रत्ययः विच् अपि अनुवर्तते। सो मनिन् क्वनिप् वनिप् विच् इति प्रत्ययचतुष्टयम् आतः इति धातोः विशेषणम् इति कृत्वा आकारान्तेभ्यः धातुभ्यः इति अस्माभिः स्वीकरणीयं भवति। तर्हि आकारान्तेभ्यः धातुभ्यः सुपि उपपदे छन्दसि विषये मनिन् क्वनिप् वनिप् विच् इति एते प्रत्ययाः भवन्ति इति वृत्ति सूत्रस्य अर्थः। सो हियर सुपि उपपदे अत्र सुप् उपपदं तु न निर्धारितम्। एनी सुप् यू कैन टेक। ऑफ कोर्स वी हैव टू फॉलो द उच्चार्यमाण शब्दाः। देन प्रत्ययाः मनिन् क्वनिप् वनिप् विच् एते प्रत्ययाः पृथक्तया भवन्ति, सर्वेषां न भवन्ति। We will take the first example for manin pratyayah. Manin pratyaya yoge first udaharanam. Su iti upapade dan dane iti dhatoho manin pratyayah bhavati. Su da dhatuhu da to give. Suda tasmat manin. Manin means nakarah itvam ikarah uchcharanartham. Man iti shishyate. Suda man. Atra shobhanam dadati ityarthe sudaman. Sudaman iti pratipadika shabdah. Tasya prathama ekavachanam sudama bhavati. Sudama iti padam. Shobhanam dadati ityarthe. The second example for manin pratyaya is ashva shabde upapade stha dhatoho manin pratyayah. We are taking akaranta dhatuhu only. Ashva shabde upapade stha iti dhatoho manin pratyayah bhavati. Ashvahaiva tishtati इत्यर्थे अश्व उपपदम अश्व प्लस स्था धातुः प्रत्ययः मन अश्वस्थामन् इति प्रातिपदिकं भवति। अत्र पुरुषोदरादि सूत्रेण अत्र सकारस्य तकारो भवति। अश्वस्थामन् इति स्थिते अश्वत्थामन् भवति। अश्वत्थामन् इति प्रातिपदिकं भवति। तस्य प्रथमा विभक्ति एकवचनम अश्वत्थामा भवति। अश्वत्थामा is a famous personality in Mahabharatam. Dronacharya's son is supposed to be a Chiranjeevi. Then with these two examples of manin, next kvanip we will take. Another two examples in kvanip. शोभनम दधाति इत्यर्थे सु इति उपपदम शोभनार्थे सु इति उपपदम दधाति मीन्स धरति अथवा पोषयति इत्यर्थः। धा धातुः सु उपपदम धा धातुः वनिप् प्रत्ययः। क्वनिप् मीन्स ककारः इत् भवति, वन् शिष्यते। सुधावन्। अत्र सुधा इति आकारस्य
घुमास्था गापा जहाति साम नीति इति सूत्रेण ईत्वं भवति. सो सुधावन बिकम्स सुधीवन. सुधीवन इति प्रातिपदिकं. प्रथमपुरुष एकवचने सुधीवा इति रूपं भवति. शोभनं ददाति इत्यर्थे सुधीवा. Because of vani prachaya, vakara is coming here. Another example for kvanip is शोभनं पिबति इत्यर्थे पा धातुः. शोभन अर्थे सु इति उपपदं. सु पा प्लस वन प्रत्ययः. अत्रापि घुमास्था गापा जहाति साम नीति इति सूत्रेण ईत्वं भवति. पा इत्यस्य पी भवति. सुपीवन्. प्रथमा विभक्ति एकवचने सुपीवा. Now we will take up vanip pratyayah. Vanip मध्ये पकारः इत्वम् इकारः उच्चारणार्थः वन इति प्रत्ययो भवति. भूरि ददाति इत्यर्थे. भूरि means प्रभूतम्. He gives plentifully इत्यर्थे भूरि ददाति इत्यर्थे भूरि शब्दः उपपदं. दा धातुः वन प्रत्ययः. भूरि दावन्. प्रथम पुरुष एकवचने भूरि दावा भवति. वनि प्रत्ययस्य अन्यत् उदाहरणं घृतं पिबति इत्यर्थे. घृत मीन्स घी. पिबति ड्रिंक्स. ही ड्रिंक्स घी. घृत इति उपपदं. पा धातुः वन प्रत्ययः. घृत पावा इति प्रातिपदिक शब्दः. तस्य प्रथमा विभक्ति एकवचने घृत पावन् भवति. Now we will take up विच् प्रत्ययः. Another 3 examples for विच् प्रत्ययः. कीलालं पिबति इत्यर्थे. कीलालं means अमृतम्. अमृतं पिबति इत्यर्थे. These are the examples given in the Shastra. That is why the same examples are taken here. कीलालं पिबति इत्यर्थे. कीलाल शब्दः उपपदं. सुबन्तम् उपपदं. पा धातुः कीलाल पा विच् प्रत्ययः. विच् सर्वलोपि. सो कीलालपाः भवति. कीलालपाः मीन्स कीलालं पिबति. अनदर एग्जाम्पल शुभं याति. अत्रापि आकारान्त धातुभ्यः एव एतत् कार्यं. शुभं याति. शुभम याति means he moves, he goes happily. शुभम याति इति अर्थे शुभ शब्दः उपपदं. या धातुः विच् प्रत्ययः सर्वलोपि. शुभं याः इति पदम्. Third example for विच् प्रत्यय is उपपूर्वक. उप इति उपपदं. दा धातुः. उप दा प्लस विच् प्रत्ययः सर्वलोपि. उपदाः इति रूपं भवति. अन्येभ्योऽपि दृश्यते इज द नेक्स्ट सूत्रम्. अन्येभ्योऽपि दृश्यते. अन्येभ्यः. अन्येभ्यः इट refers to the previous sutra. आकारान्तेभ्यः धातुभ्यः इत्युक्तम्. अत्र अन्येभ्यः means न अकारान्तेभ्यः धातुभ्यः. न आकारान्तेभ्यः धातुभ्यः. मनिन् क्वनिप् वनिप् इति प्रत्ययाः previously they were told in the sutra. Here अनाकारान्तेभ्यः धातुभ्यः एते प्रत्ययाः दृश्यन्ते इति अत्र विषयः. पूर्वसूत्रात् विच् अपि भवति. Here also विच् अपि भवति. So we take up the prayogas. अन्ये अनाकारान्तेभ्यः इत्युक्तं किल. Different from आकारान्त. So we will take other dhatus. Shru himsayam. Riukarantah dhatuhu.
हिंसायाम् इत्यर्थे श्रु धातुः शृणाति इति साधारण लट् रूपम् शोभनम् इत्यर्थे सु इति उपपदं स्वीकृत्य सु इति उपपदं श्रु इति धातुः मनिन् प्रत्ययः भवति मनिन् मीन्स् मन् शोभनं शृणाति इत्यर्थे सु उपपदं श्रु इति धातुः मन् प्रत्ययः सु श्रु मन् इति स्थिते अत्र सुशर्मन् इति भवति नाम श्रु इत्यस्य गुणो भवति शर् भवति सुशर्मन् सुशर्मन् इति उपपदं सुशर्मन् मीन्स् शोभनं शृणाति इत्यर्थे तस्य प्रथमपुरुष एकवचनं सुशर्मा भवति अस्य धातोः कदाचित् आशीर्वार्धोऽपि भवति मनिन् प्रत्ययस्य नौ वी विल टेक अप क्वनि प्रत्ययः प्रातः इति उपपदं प्रातः शब्दे उपपदे इण् धातुः इणः क्वनि प्रत्ययो भवति क्वनिप् मीन्स् ककारः इत् पकारः इत् इकारः उच्चारणार्थः वन् इति शिष्यते तो प्रातर् प्लस् धातुः प्रातर् इति उपपदं प्रातः प्रातर् प्लस् इ प्लस् वन् अत्र क्वनि प्रत्ययः पित् प्रत्ययः ह्रस्वस्य पिति कृति तुक् इति सूत्रेण अत्र तुगागमो भवति सो प्रातर् प्लस् इवन् इति स्थिते प्रातर् प्लस् इवन् इत्वन् भवति ई धातोः अनन्तरं तुगागमः प्रातर् इत्वन् भवति प्रथमपुरुषे एकवचने प्रातरित्वा प्रातरित्वा प्रातरित्वानौ प्रातरित्वानः इति त्रीणि रूपाणि प्रथमाविभक्तौ भवन्ति नौ विल टेक अप वनि प्रत्ययः वनिप् विपूर्वपदे उपपदे जनी प्रादुर्भावे इति धातोः वनि प्रत्ययो भवति विपूर्वक जन धातुः प्रादुर्भाव मीन्स टेकिंग बर्थ वि जन प्लस प्रत्ययः वन अत्र वि जन प्लस वन इति स्थिते अत्र किं भवति विजायते विशेष रूपेण जायते टेक्स बर्थ इन ए स्पेशल वे इत्यर्थे वि जन प्लस वन विजावा इति रूपं भवति अत्र विट् वनोः अनुनासिकस्य इति सूत्रेण अत्र नकारस्थाने आकारादेशो भवति विजन् बिकम्स् विजा विजावन् विजावन् तस्य प्रथमपुरुष एकवचनं प्रथमा विभक्ति एकवचनं विजावा इट टेक्स बर्थ इन ए स्पेशल वे इत्यर्थः Another example for vanip अग्रे इति उपपदम् अग्रे गच्छति इत्यर्थे अग्रे गम् प्लस वनिप् पूर्ववत् अत्र नकारस्थाने आकारः विट् वनोः अनुनासिकस्य इति सूत्रेण then it becomes मकारः becomes आकारः अग्रे गावन् भवति अग्रे गावन् वन् प्रत्ययः गम् becomes गा अग्रे गावन् प्रथमा विभक्ति एकवचनम् अग्रे गावा इति अग्रे गच्छति इत्यर्थः now we will take up one example on which प्रत्ययः ऋष हिंसायाम् इति धातुः ऋष हिंसायां विचि विचि सर्वलोपि ऋष प्लस विचि इति स्थिते रेषु भवति गुणत्वेन रेषु भवति जस्त्वं भवति रेड् भवति
विकल्पेन चर्त्वम् अपि भवति रेट् भवति रेट् इत्युक्ते हिंसकः इत्यर्थः अत्र सूत्रे अपि शब्दः वर्तते अपि शब्दः तस्य अर्थः we can take other dhatus also and other upapadas also so वर्तमान नियमा निरस्य प्रत्ययाः भवन्ति वाच्यार्थ इति वाच्यार्थः उपपदं विना अपि एते प्रत्ययाः दृश्यन्ते सो उपपदं विना उदाहरणं स्वीकुर्मः धा धातोः वनि प्रत्ययः अत्र उपपदं नास्ति धा प्लस वन घुमास्था गापा जहाति साम मिति इति सूत्रेण अत्र ईत्वं भवति तर्हि धा धी भवति धीवन् भवति धा प्लस वन धा धी भवति धीवन् प्रथमपुरुषे एकवचने धीवा धरति इत्यर्थः पा धातुः प्लस वन प्रत्ययः वितौट उपपदं पा प्लस वन इति स्थिते अत्र पा आकारस्य ईकारः पीवन् भवति पीवा इति प्रथमपुरुष प्रथमा विभक्ति एकवचनं पिबति इति अर्थः अत्र दृश्यते इति अत्र वर्तते सूत्रे इति दृश्यग्रहणम् अत्र शिष्टानां प्रयोगानां अनुसरणं कर्तव्यं न तु अस्माभिः स्वच्छन्देन किमपि प्रत्ययः किमपि शब्दः न उत्पादनीयः इत्यर्थः प्रयोगे गम्यमाने शिष्टानाम् आचार्याणां प्रयोगेषु यथा भवति तथैव स्वीकरणीयः न अन्येभ्यः इति पूर्वसूत्रं केवलं छन्दसि भवति एतत् सूत्रं छन्दसि भाषायां च भवति नौ वी विल गो टू द नेक्स्ट सूत्र क्विप् च छन्दसि भाषायां च इति अनुवर्तेते अत्र क्विप् प्रत्ययस्य आरम्भः अत्र धातुः अनुक्तः उपपदेभ्यो भवति निरुपपदेभ्यो अपि भवति यथा पूर्वं छन्दसि भाषायां च भवति सर्वधातुभ्यः सोपपदेभ्यः निरुपपदेभ्यश्च छन्दसि भाषायां च क्विप् प्रत्ययो भवति नौ वी विल टेक सम एग्जांपल्स उखायाः स्रंसते इत्यर्थे अत्र उखा इति उपपदं स्रंस् इति धातुः स्रंसु ध्वंसु अवस्रंसने इट मीन्स falling down इत्यर्थः उखा means that is one a plate like vessel on which the food substances are baked so उखायाः स्रंसते इत्यर्थे उखा स्रंस इति धातुर्भवति तस्मात् क्विप् प्रत्ययः उखा स्रंस क्विप् क्विप् सर्वलोपी भवति अनिदितां हल उपधायाः ङिति इति सूत्रेण अत्र अनुनासिक लोपो भवति स्रंस मध्ये स्र न स नकारस्य लोपो भवति स्रस् भवति उखा प्लस स्रंस प्लस स्रंस इति स्थिते उखास्रस् भवति अत्र वसु स्रंसु ध्वंसु अनडुहां दह इति सूत्रेण अत्र स्रस् धातोः सकारस्य दत्वं भवति अवसाने इति विकल्पेन चर्त्वं भवति सो स्रस् बिकम्स श्रद् एंड देन स्रत् उखास्रत् इति रूपं भवति उखास्रत् मीन्स the substance which has fallen down from the baking vessel. Second example is parnat dhvamsate ityarthe. Parna means leaf. It is falling down from the leaf.
इत्यर्थे पर्ण इति उपपदं ध्वंस इति धातुः क्विप् प्रत्ययः वसु स्रंसु इत्यादि सूत्रेण अत्र दकारो भवति सकारस्य अनुनासिक लोपो भवति ध्वंस विल बिकम ध्वस् and then ध्वद् विकल्पेन चर्त्वं ध्वत् पर्णध्वत् इति रूपम्. Another example is वाहात् भ्रश्यति इत्यर्थे. वाह means अश्वः. अश्वात् अधः पतति इत्यर्थे वाह प्लस भ्रंश प्लस क्विप्. यथा पूर्वम् अत्र भ्रंश अधः पतने इति सर्वलोपि उपधा अनुनासिक लोपः सत्वं प्रश्चादि सूत्रेण जस्त्वं चर्त्वं च अन्येषामपि दृश्यते इति सूत्रेण अत्र दीर्घोऽपि भवति. So it becomes vaha bhrams plus quip, it becomes vaha bhrat. Now we will go to the next sutra. Sthaha kacha. Supi iti anuvartate. Ka iti pratyayah atra विधीयमानः वर्तते. चकारात् क्विप् अपि भवति. उपसर्गे अपि अनुपसर्गे अपि. धातु हि स्था. स्था गति निवृत्तौ इति धातुः. स्टैंडिंग स्टिल, हैविंग स्टॉप्ड द मोशन स्टैंडिंग. स्था इति धातोः सुपि उपपदे कप्रत्ययो भवति. चकारात् क्विप् च भवति. अत्र एग्जाम्पल वी विल टेक. शमि तिष्ठति इत्यर्थे कप् प्रत्ययः. शमि तिष्ठति. शमु उपशमे इति. शमि तिष्ठति इत्यर्थे शम् उपपदं स्था धातुः कप् प्रत्ययः. सो आतो लोप इति च इति सूत्रेण आकारस्य लोपो भवति. सो स्था बिकम्स स्थ. शंस्थः इति रूपं भवति. व्हेन कप् प्रत्यय इज यूज्ड शंस्थः शमि तिष्ठति इत्यर्थे. क्विप् अपि अस्ति किल. क्विपि शम् इति उपपदं स्था धातुः अत्र शंस्थाः इति रूपं भवति. किमर्थमिदम् उच्यते इति प्रश्नः क्रियते. यावत् सुपिस्थः इति पूर्वसूत्रेण 3 to 4 सूत्रसङ्ख्या, तेन सूत्रेण सुपिस्थः इति कप्रत्ययः सिद्धः एव. अन्येभ्योऽपि दृश्यते इति क्विप् च भवति coming sutrena. So why this is again taken up here? When stha dhatu, when already it is obtained by earlier sutra and also by the coming sutra, why this is taken here separately? That is, the samadhanam is, the reply for that objection is, shemi dhatoho sanyayam iti purva sutrena ach pratyaya vihitah. So acham badhayitum eshaha prayogaha. Another sutra. Supi ajatau ninihi tachilye. Dhatoho iti anuvartate. Supi ajatau. Subante upapade. Ajatau. Subantam upapadam jativachaka mabhut. Subantam upapadam which we are employing in the sutra prayoga, that should not be jativachaka. What is jati? A species, a separate class, one of the kinds. For example, pasu jati is there, pushpa jati is there, phala jati is there, manushya jati is there, purusha jati ichadi. Brahmana jati ichadi. So, subantam
जातिवाचकशब्दः न भवति चेत् ताच्छील्ये इत्यर्थे धातोः निनि प्रत्ययो भवति. So we are starting this nini pratyaya here for coming 9 sutras or say 9 sutras. This nini will continue. Subante upapade ajativachake tachilyarthe. Now let us take up the meaning of this tachilya. Tachilyam means, previously it was explained, swabhavata tasya sahaja swabhavaha ityarthe tachilyam. Tat silaha tachilaha. Tachilasya bhavaha tachilyam. Saha tasya swabhavaha ityartha. Sahaja swabhavaha iti. Ajativachini shubante upapade ताच्छील्ये गम्यमाने धातोः निनि प्रत्ययो भवति. We'll take some examples. उष्णं भुङ्क्ते इति अर्थे. उष्णं भुङ्क्ते, that is, a particular person has got the habit. By nature, he prefers to eat hot substances only, hot food only. उष्णं भुङ्क्ते इति स्वभावशीलतया उष्ण इति उपपदं धातुः भुजि प्रत्ययः निनिः. निनिः मीन्स् इन्. अत्र नकारः वृद्ध्यर्थः. बिकास् वृद्धि अवकाशः नास्ति अत्र इति कृत्वा उपधा गुणः भवति. भुजि भोज् भवति प्लस् इन् भोजिन् भवति. उष्णभोजिन् इति प्रातिपदिकशब्दः. प्रथमपुरुष एकवचने, प्रथमा विभक्ति एकवचने उष्णभोजी इति रूपं भवति. उष्णभोजी मीन्स् he has got the natural nature of eating only hot food. शीतं भुङ्क्ते, opposite. शीतं भुङ्क्ते इत्यर्थे he has got the habit of eating only cold substances. शीतं भुङ्क्ते इत्यर्थे शीत उपपदं भुजि धातुः निनि प्रत्ययः उपधा गुणः इन्. शीतभोजिन्. प्रथमा विभक्ति एकवचने शीतभोजी भवति. देन् अजातौ इति अत्र अपवादः कृतः. Exception has been given. Why this exception has been given? Suppose सुबन्तपदं जातिवाचकं भवति, अत्र एतत् प्रत्ययः निनि प्रत्ययः न भवति इति वक्तुम्. Example is ब्राह्मणान् आमन्त्रयिता. He has got the habit of inviting Brahmana jati purushaः for counseling, for self-counseling. ब्राह्मणान् आमन्त्रयिता. अत्र आमन्त्रयित आङ्गपूर्वक मंत्र गुप्तभाषणे इति धातोः अत्र तृच् प्रत्ययः has been taken here. आमन्त्रयितृ भवति. प्रथमा विभक्ति एकवचने आमन्त्रयिता भवति. अत्र ताच्छील्यार्थे एव निनि प्रत्ययः विहितः. Why this ताच्छील्यार्थ is taken? सामान्यतया तस्य स्वभावः तादृशः वर्तते इति तत्रैव एतद् निनि प्रत्ययो भवति. अन्यथा निनि प्रत्ययो न भवति. फॉर एग्जाम्पल उष्णं भुङ्क्ते कदाचित्. Occasionally, once in a while, he eats hot food. It is not his nature. Uष्णं भुङ्क्ते कदाचित्. अत्र निनि प्रत्यय has not been employed. अत्र सुपि इति वर्तमाने, सुपि इति अनुवर्तमाने पुनः सुब्ग्रहणम् अत्र सुपि अजातौ इति सुब्ग्रहणं किमर्थं कृतम्? एतद् उपसर्गनिवृत्त्यर्थं गृहीतं. नाम उपसर्ग विना एव धातुः स्वीकरणीयः इति. तदर्थमेव भुज्जि इत्यादि धातवः उपसर्गं विना एव
वार्तिकमध्ये अत्र उपपदं वर्तते उत् प्रतिभ्याम् आङ्गि सर्तेः उपसंख्यानम्। उत् प्रतिभ्याम्, उत् and prati, these are the upapadams. आंगी, आंगी इति उपसर्ग. So उत् प्लस आंग, प्रति प्लस आंग इति एतत् पूर्वं भवति. धातुः सर्ति धातुः, सर्ति मीन्स श्रु धातुः, श्रु गतौ इति धातुः. उपसंख्यानम्, श्रु गतौ इति धातोरपि उत् प्रतिभ्याम् आंगी निनि प्रत्ययः वक्तव्यः इति वार्तिकस्य अर्थः. उत् प्लस आंग प्लस श्रु, उपसर्गे उत्, आंग उपसर्गः, श्रु धातोः निनि वक्तव्यः. तो उत् प्लस आ, श्रु धातुः निनि प्रत्ययः इन्. उत् प्लस आ उदा भवति, उदासारिण्यः. बिकास् आफ् दि वृद्धिकारकत्वम् अत्र श्रु बिकम्स् सार्, सारिन् भवति. बहुवचने उदासारिण्यः. उदासारिणी इत्यस्य बहुवचनमेतत्. प्रतिपूर्वक आंग उपसर्गः, प्रति आ श्रु निनि प्रत्ययासारिण्यः इति अत्र प्रति आंग पूर्वक श्रु धातोः इन् प्रत्यययोगे प्रत्यासारिण्यः, प्रत्यासारिणी इति अत्र स्त्रीलिङ्गे प्रत्यासारिणी भवति, प्रत्यासारिण्यः इति बहुवचनम्. Another vartikam we will read. साधुकारिणी च धातोः निनि प्रत्ययो भवति इति अनुवर्तते. साधुकारिणी, साधुकारिणी मीन्स साधु करोति इत्यर्थे. साधु करोति इत्यर्थे, साधु करोति इत्युक्ते नैपुण्येन करोति इत्यर्थे श्रु धातोः निनि प्रत्ययो भवति. साधु उपपदं कृ इति धातुः प्रत्ययः निनि इन्. साधु प्लस कृ प्लस इन् वृद्धि, साधुकारिन्. साधुकारिन् प्रथमा विभक्ति एकवचनं साधुकारी भवति. साधुकारी इत्युक्ते साधु करोति, नैपुण्येन करोति इत्यर्थः. साधु यच्छति इत्यर्थे, यच्छति मीन्स दानं करोति. साधु he gives very liberally इत्यर्थे, साधु यच्छति इत्यर्थे सा साधु उपपदं दा इति धातुः, तस्य आदेशः यच्छ. साधु दा निनि प्रत्ययः. अत्र दा इति आकारान्त धातुः. आतो युक् इति, आतो युक् चिण् कृतोः इति सूत्रेण युगागमो भवति, यकारागमो भवति. धातोः युगागमः. साधु दाय इन् भवति, साधु दायिन् भवति. प्रथमा विभक्ति एकवचने साधु दायी. These examples are not in ताच्छील्यार्थ. अताच्छील्यार्थः एषः योगः. Another vartikam we will take up. ब्रह्मणि वदः. अत्र ब्रह्म इति उपपदं, ब्रह्मन् शब्दः, निनि प्रत्ययः, धातुः वद्. एतदपि अताच्छील्यार्थः आरम्भः. ब्रह्मवादिनः इति प्रयोगः. ब्रह्मवादिनः वदन्ति. ब्रह्म शब्दः उपपदं, वद इति धातुः इन् प्रत्ययः. ब्रह्मवादिन् प्रथमपुरुषे प्रथमा विभक्ति एकवचने ब्रह्मवादी, ब्रह्मवादं करोति. ब्रह्मवादम् इत्युक्ते सर्वं ब्रह्म, सर्वं खल्विदं ब्रह्म इति
यद् उच्यते उपनिषत्सु तद् वादं करोति इत्यर्थः. नौ वी विल टेक अप द नेक्स्ट सूत्र. कर्तरि उपमाने निनिः धातोः इति अनुवर्तते. कर्तरि उपमाने इत्युक्ते कर्ता यत्र उपमानशब्दः कर्ता यत्र इति अर्थः. उपमानशब्दः कर्ता यत्र धातोः निनि प्रत्ययो भवति. व्हाट इज उपमानशब्दः? उपमीयते अनेन इति उपमानं. that which anything is compared with. Upamanam is generally conveyed by certain avyayas like iva, yatha, evam. Kartruvachini upamane upapade dhatoho niniprachayo bhavati. We will take one example with upamana. Ushtraha iva kroshati. Krushi dhatuhu. Krusha ahvane rodane cha. Ushtraha iva. Ushtra means camel. One who wails like a camel, who makes sounds like camel while in grief. Ushtraha iva kroshati ityarthe. Ushtra shabdaha upapadam. Krushi dhatuhu nini prachayah. Upadha gunaha bhavati. उष्ट्रक्रोशिन् भवति. प्रथमा विभक्ति एकवचने उष्ट्रक्रोशी इति रूपं भवति. Another example, ध्वान्तः इव रौति. Rauti means ru shabde. Rauti means the sound making of birds. ध्वान्तः इत्युक्ते काकः, crow. Dhvantah iva rauti. One who sounds or make noises like a crow. So dhvantah atra upamana shabdaha. Tad kartari bhavati. Dhvanta is the upapadam. Ru iti dhatuhu. Nini prachayah. Dhvanta ru plus in iti sthite. Atra because of nini nakaraha ruddhikarakaha ru rau bhavati. Dhvanta rau plus in. Atra rau aukarasya avadeshah. Dhvanta ravin bhavati. Prathama vibhakti ekavachane dhvantva dhvanta ravi. Atrapi atachilyaarthaha arambhaha jatyardhova. Then why this kartari is told? So the upamana shabdaha should be used here as karta. So other than karta, suppose upamana shabdaha is used as karma, that this prachaya will not be obtained. Apupaniva bhakshayati masan. Apupaniva bhakshayati masan. What does it mean? He eats the black gram seeds. Just like he eats a baked food, he eats black gram seeds also. Black gram seeds are just raw material. Just as he takes baked food, in the same way, upamanam, he eats masa seeds also. So, apupaniva iti yatra, apupaniti karmani prayo, karma shabdaha. So, karmani upamane atra esaha prachayah na bhavati, apupaniva bhakshayati masan. Iti we have to write in this fashion only. We should not use nini prachayah. Upamane iti kim? So, kartu shabdaha upamana shabdaha bhavet. If it is not upamanam, this prachaya is not employed. Ushtraha kroshati.
पूर्वम् उष्ट्रः इव उक्तम्. उष्ट्र वास् उपमानं देर्. उष्ट्रः क्रोशति. Camel makes sounds. Camel roars. Camel roars in grief. उष्ट्रः क्रोशति. अस्मिन् अर्थे निनि प्रत्ययो न भवति. नेक्स्ट सूत्र व्रते धातोः निनिः इति अनुवर्तते. सुपि अपि. व्रते, व्रता मीन्स एनी religious duty imposed by shastras. Then vrate gamyamane, when the sentence, when the prayoga contains the meaning of vrata, vratacharanam, vrate gamyamane subante upapade dhatoho niniprachayo bhavati. That means vrata should be meant here when dhatu upapada prachaya samudayah, that word is used, tatra vrata vishayah bhavet. Udaharanam, vrate gamyamane seeing dhatoho sthandila iti upapade nini prachayah. Sthandile sete. One person is practicing a vrata, a shastrik niyama. He sleeps, he is supposed to sleep on earth uncovered or a stony surface without cover. So, sthandile sete icharthe, seeing iti dhatuhu, tasmat nini prachayah vruddhi, she becomes shay. Then ayadesha shayin bhavati. Sthandila shayin iti prayoga. Pradhama vibhakti ekavachanam sthandila shayi. A person who sits, who sleeps on a stony surface without any cover, or sleeps on earth. Sometimes when a yajna is conducted, the yajamana of the yajna is supposed to sleep nearby the Agnihotram all through the night on a hard rock. Another example is Ashraddham bhunkte. This is also vratacharanam. Ashraddham. Ashraddham means Shraddham means a food which is offered for ancestors. Ashraddham means food different from Shraddha. Ashraddham bhunkte charte. Ashraddha iti upapadam bhuji dhatuhu nini prachayah. Ashraddha bhojin bhavati. Prathama vibhakti ekavachane ashraddha bhoji. Atra etad udaharana dvayamapi vrata vishayaka niyamaha. Ete niyamaha yaha vratam palayati saha eva niyaman palayati. Kamachara praptir na bhavati tatra. A person who can perform an action as per his will and pleasure, a restrictive injunction is imposed on him by Shastras. Atra, why this is specifically mentioned here? That has got a restrictive meaning here. When seeing dhatu is used, sthandila shabda upapadam is used, tatra eva eshaha prayoga bhavati, natu anyatra. Evancha bhojanam bhavati yatra ashraddhameva bhunkte tatra eva etad prayoga, anyatha na bhavati. Vrate iti kim? Why this vrata shabda is taken here? So, avrata vishaye atra eshaha nini prachayo na bhavati iti udaharanattvena darsaniyam. Sthandile devadattaha sete.
This gentleman, Devadatta, he sleeps on a hard surface. Not as a vrata, generally. Hatachilyardham arambha. Atra nini prachayo na bhavati. Sthandilashai iti prayogaha na bhavati. We will take up the next sutra. Bahulam abhichnye ninihi iti anvartate. Bahulam abhichnye nini prachaya. Any dhatu can be taken. Atra upapadam also anything can be taken. Yukta upapadam svikartum shakyam. Abhichnyardhe bhavati. Atra abhichnyardha gamyamanaha bhavet. Abhichnyam means paunah punyam, doing a particular action again and again. That means doing an action with a great devotion to it. This is not Tachila Shabdaha, with a great devotion. Inclined towards that action, not by nature, but by devotion. Udaharanam svikurmaha. Atra abhichnyardhe dhatoho bahulam niniprachayo bhavati. Atra bahula vyavastha etad anantaram udahriyate. Bahula vyavastha means it is used only on certain dhatus with certain upapadas. Kasayam pibati abhichnye icharte. Kashaya payinaha gandharaha. The people, the inhabitants of Gandhara Desha, Gandhara is the present Afghanistan, is called Gandhara previously. The inhabitants of Gandhara Desha, they drink a sour liquid, Kashaya liquid, just for medicinal use, as a sort of curing the disease. Kashaya iti upapadam, pa dhatuhu, nini prachayaha. Atra pa iti akaranta dhatuhu ato yuk chin krutoho iti sutrena dhatoho anantaram yakaragamo bhavati. Kashaya pa plus y plus in. Kashaya payin. Pradhama ekavachane kashaya payi bhavati. Bahuvachane kashaya payinaha bhavanti. Kshiram pibati icharthe. Kshirapayinaha usinaraha. Usinara is this country's name, previous names. The inhabitants of Usinara Desha, they are drinkers of milk, intending a medicinal cure. Kshirapayinaha. Kshira plus padhatuhu in prachayaha yugagamaha. Kshirapayinaha. Sauvirapayinaha bahlikaha. Bahlika deshasthaha. The inhabitants of Bahlika Desha, they are they drink the juice of jujube tree. Sauvira. Sauviram pibanti, for medicinal use. Sauvira payinaha bahlikaha. Atra bahulagrahanam krutam. That means in certain places with certain upapadas and with certain dhatus, this is not allowed. For example, kulmasha khadaha iti prayogaha. Kulmasam khadati icharthaha. Abhichnyam bhavati, tatparata bhavati eva, kintu atra खाद धातु वर्तते कुल्मास उपपदम वर्तते तस्मिन् उपपदे तस्य धातोः निन् प्रत्ययो न भवति. Then what is the alternative प्रत्यय? कुल्मासं खादति इति कर्मणि प्रयोगः. कुल्मासम् इति कर्मणि अण् इति अत्र अण् प्रत्ययो भवति. खाद प्लस अण् इति स्थिते खादः इति रूपम्.
कुल्माषखादः। ए ग्रूयल कुल्माष इत्युक्ते ए ग्रूयल प्रिपेर्ड ऑफ कुल्माष ग्रेन। कुल्माषखादः इति अण्प्रत्ययः भवति, निनि प्रत्ययो न भवति। विथ दिस सूत्र we will come to the end of this lesson, and this nini will be continued in some other sutras also in the next class. Om Sahanavavatu Sahanau Bhunaktu Saha Viryam Karavavahai Yasvinavadhitamastu Ma Vidvishavahai. ओम शांति शांति शांति।